शृणुष्वा मुनिशार्दूलं सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सर्वसौभाग्यदायकम्। देदीप्यमानं मुकुटं स्मरणमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युति नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहन जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रिया पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकस्तोत्रं लिखित्वा भुजपत्रकै दधाति याः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगी मुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च हसने पातु जिह्वां मे दितिनन्दनः। पादौ केतु सदा पातु वाराह सर्वाङ्गमेव च तितयोष्टि दिशः पातु नक्षत्राणि वपुः असौ राशि सदा पातु योगाश्च च गुह्यं लिङ्गं सदा पातु सर्वे ग्राहाः शुभप्रदाः। अणिमादिनी शर्वाणि लभते यः पठेद्ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयता सुधिः। सचिरायु सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। नरार्थी लभते भार्यां सुरूपं सुमनोहराम्। रोगी रोगात् प्रमुच्येत बन्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। याः करे धारये नित्यं भयं तस्या न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवाङ्गनागमः। सर्वपापे प्रमुच्येत कवचस्य च धारणा। नारी वामभुजे धृत्वा सुखे वर्या समन्वितां काकवद्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहवपत्या जीववत्सा कवचस्या प्रसादतः।